ॐ नमो भगवते वासुदेवाय। राजोवाच कस्य हेतोः परित्यक्ता आचार्येणात्मनः सुराः एतदाचक्ष्व भगवन् शिष्याणामक्रमं गुरौ। श्रीशुक उवाच इन्द्रस्त्रिभुवनैश्वर्यमदोल्लङ्घितसत्पथः मरुद्भिर्वसुभिरुद्रैरादित्यैर्ऋभुभिर्नृप विश्वे देवैश्च साध्यैश्च नासत्याभ्यां परिश्रितः सिद्धचारणगन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधराप्सरोभिश्च किन्नरैः पतगोरगैः निषेव्यमानो मघवान् स्तूयमानश्च भारत उपगीयमानो ललितमास्थानाध्यासनाश्रितः पाण्डुरेणातपत्रेण चन्द्रमण्डलचारुणा युक्तश्चान्यैः पारमेष्ठैश्चामरव्यजनादिभिः विराजमानः पौलोम्यासहार्धासनया भृशं स यदा परमाचार्यं देवानामात्मनश्चः नाभ्यनन्दत सम्प्राप्तं प्रत्युत्थानासनादिभिः वाचस्पतिं मुनिवरं सुरासुरनमस्कृतं नोच्चचालासनादिन्द्रः पश्यन्नपि सभागतम् ततो निर्गत्य सहसा कविराङ्गिरसः प्रभुः आययौ स्वगृहन्तोष्णीं विद्वान् श्रीमदविक्रियाम् तर्ह्येव प्रतिबुद्धेन्द्रो गुरुहेलनमात्मनः गर्हयामास सदसि स्वयमात्मानमात्मना। अहो बत ममासाधु कृतं वेदभ्रबुद्धिना यन्मयैश्वर्यमत्तेन गुरुः सदसि कात्कृतः को गृध्येत्पण्डितो लक्ष्मीन् त्रिविष्टपपतेरपि ययाहमासुरं भावन्नीतोऽद्य विबुधेश्वरः ये पारमेष्ठ्यन्धिषणमधितिष्ठन्न कञ्चन प्रत्युत्तिष्ठेदिति ब्रूयुर्धर्मन्तेन परं विदुः तेषां कुपथदेष्ट्ॄणां पततान्तमसि ह्यधः ये श्रद्दध्युर्वचस्ते वै मज्जन्त्यश्मप्लवा इव अथाहमराचार्यमगाधधिषणं द्विजं प्रसादयिष्ये निषठः शीर्ष्णा तच्चरणं स्पृशन् एवं चिन्तयतस्तस्य मघो नो भगवान् गृहात् बृहस्पतिर्गतो दृष्टां गतिमध्यात्ममायया गुरोर्नाधिगतः संज्ञां परीक्षन् भगवान् स्वराट् ध्यायन् धियासुरैर्युक्तः शर्मणा लभतात्मनः तच्छ्रुत्वैवासुराः सर्व आश्रित्यौशनसम्मतं देवान् प्रत्युद्यमं चक्रुर्दुर्मदा आततायिनः तैर्विसृष्टेषुभिस्तीक्ष्णैर्निर्भिन्नाङ्गोरुबाहवः ब्रह्माणं शरणं जग्मुः सहेन्द्रानतकन्धराः तांस्तथाभ्यर्दितान् वीक्ष्य भगवानात्मभूरजः कृपया परया देव उवाच परिसान्त्वयन् ब्रह्मोवाच अहो बत सुरश्रेष्ठा ह्यभद्रं वः कृतं महत् ब्रह्मिष्ठं ब्राह्मणं दान्तमैश्वर्यान्नाभ्यनन्दत तस्यायमनयस्यासीत् परेभ्यो वः पराभवः प्रक्षीणेभ्यः स्ववैरिभ्यः समृद्धानाञ्च यत्सुराः मघवन्द्विषतः पश्य प्रक्षीणान् गुर्वतिक्रमात् सम्प्रत्युपचितान् भोजः काव्यमाराध्यभक्तितः आददीरन्निलयनं ममापि भृगुदेवताः त्रिविष्टपङ्क्तिं गणयन्त्यभेद्यमन्त्रा भृगूणामनुशिक्षितार्थाः
न विप्रगोविन्दगवेश्वराणां भवन्त्यभद्राणि नरेश्वराणां तद्विश्वरूपं भजताशो विप्रन्तपस्विनं त्वाष्ट्रमथात्मवन्तं सभाजितोऽर्थान् स विधास्यते वो यदि क्षमिष्यध्वमुतास्य कर्म। श्रीशुक उवाच त एवमुदिता राजन् ब्रह्मणा विगतज्वराः ऋषिं त्वाष्ट्रमुपव्रज्य परिष्वज्येदमब्रुवन्। देवा ऊचुः वयं ते तिथयः प्राप्ता आश्रमं भद्रमस्तु ते कामः सम्पाद्यतान्तातपितॄणां समयोजितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सताम् अपि पुत्रवतां ब्रह्मन् किमुत ब्रह्मचारिणाम्। आचार्यो ब्रह्मणो मूर्तिः पिता मूर्तिः प्रजापतेः भ्राता मरुत्पतेर्मूर्तिर्माता साक्षात् क्षितेस्तनुः दयाया भगिनी मूर्तिर्धर्मस्यात्मातिथिः स्वयम् अग्नेरभ्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणामार्तानामार्तिं परपराभवं तपसापनयं स्तातसन्देशं कर्तुमर्हसि। वृणीमहे त्वोपाध्यायं ब्रह्मिष्ठं ब्राह्मणं गुरुं यथाञ्जसा विजेष्यामः सपत्नांस्तव तेजसा न गर्हयन्ति ह्यर्थेषु यविष्ठाङ्घ्र्यभिवादनं छन्दोभ्योऽन्यत्र न ब्रह्मन्वयो ज्यैष्ठ्यस्य कारणम्। ऋषिरुवाच अभ्यर्थितः सुरगणैः पौरोहित्ये महातपाः स विश्वरूपस्तानाः प्रसन्नः श्लक्ष्णया गिरा। विश्वरूप उवाच विगर्हितं धर्मशीलैर्ब्रह्मवर्च उपव्ययम् कथं नु मद्विधो नाथा लोकेशैरभियाचितं प्रत्याख्यास्यति तच्छिष्यः स एव स्वार्थमुच्यते। अकिञ्चनानां हि धनं शिलोञ्छनं तेनेह निर्वर्तितसाधुसत्क्रियः कथं विगर्ह्यन्नु करोम्यधीश्वराः पौरोधसं हृष्यति येन दुर्मतिः। तथापि न प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणैरर्थैश्च साधये। श्रीशुक उवाच तेभ्य एवं प्रतिश्रुत्य विश्वरूपो महातपाः पौरोहित्यं वृतश्चक्रे परमेण समाधिना। सुरद्विषां सृजङ्गुप्तामौशनस्यापि विद्यया आच्छिद्यादान्महेन्द्राय वैष्णव्या विद्यया विभुः यया गुप्तः सहस्राक्षो जिज्ञे सुरचमोर्विभुः तां प्राह स महेन्द्राय विश्वरूप उदारधीः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे सप्तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।